असंयुक्तहस्तास्। पताकस् त्रिपताको अर्धपताकस् कर्तरीमुखः मयूराख्यो अर्धचन्द्रश्च अराळ शुकतुण्डकः मुष्टिश्च शिखराकश्च कपित्त कडकामुखः मुष्टिश्च शिखराकश्च कपित्त कडकामुखः मुष्टिश्च शिखराकश्च कपित्त कडकामुखः सूची चन्द्रकला पद्मकोश सर्पशिरस्तदा मृगशीर्ष सिंहमुखः काङ्कूलश्च अलपद्मकः चतुरो भ्रमरश्चैव हंसास्यो हंसपक्षकः सन्दंशो मुकुलश्चैव ताम्रचूट त्रिशूलकः इत्यसंयुतहस्तानाम् अष्टाविंशतिरीरितः।